1 2 जगच्चैत्रैकमन्त्रेण रामनाम्नाभिरक्षितम् यः कण्ठे धारयेत् तस्य करस्था सर्वसिद्धयः वज्रपञ्जरनामेदं यो रामकवचं स्मरेत् अव्याहताद्युः सर्वत्र लभते जयमङ्गलम् आराष्ट्रोवान् यथा स्वप्ने राम रक्षामि मां हरः तथा लिखितवान् प्रबुद्धो बुधकौशिकः आरामकल्पवृक्षाणां विरामः सकलापदाम् सकलापदाम्
अभिरामस्त्रिलोकानां रामः श्रीणां सन प्रभु सन प्रभु तरुणो रूपसम्पन्नौ सुकुमारौ पुण्डरीकौ महाबलौ महाबलौ पुण्डरीकविशालाक्षौ चिरकृष्णाजिनं कृष्णाजिनाम्बरौ फलमूलाशिनौ दान्तौ तापसौ ब्रह्मचारिणौ पुत्रौ दशरथस्येतौ भ्रातरौ रामलक्ष्मणौ शरण्यौ सर्वसर्वाणां श्रेष्ठो सर्वधनुष्मताम् रक्षः कुलनिहन्तारौ त्रायतां नो रघुत्तमो आतसज्जा धनुषा विशुस्पृशा आतसज्जधनुषा विशुस्पृशा वक्षया शुगनिषङ्गसङ्गिनो वक्षया सुगनिषङ्गसङ्गिनौ वक्षया शुगनिषङ्गसङ्गिनो वक्षया सुगनिषङ्गसङ्गिनौ रक्षणाय मम राम लक्ष्मणा रक्षणाय मम राम लक्ष्मणा वग्रतः पथि सदैव गच्छताम् वग्रतः पथि सदैव गच्छताम्